रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नायनः तृतीयः पाठः शब्द परिचयः एतत् किम् एतत् खनित्रम् अस्ति श्रमिका खनित्रम् चालयति तत् किम् तत् विश्रामगृहम् अस्ति किम् अत्र भित्तिकम् अस्ति अत्र भित्तिकम् न अस्ति एते के एते अंगुलियके स्तः स्वर्णकारः अंगुलियके रचयति ते के ते बसयाने स्तः ते बसयाने कुत्र गच्छतः ते रेलस्थानकं गच्छतः एतानि कानि एतानि करवस्त्राणि सन्ति किम् एतानि पुराणानि न एतानि तु नूतनानि तानि कानि तानि कदलीफलानि सन्ति किम् तानि मधुराणि आम् तानि मधुराणि पोषकाणि च शब्दार्थः एतत् नपुंसकलिङ्ग यः विश्रामगृहं विश्रामालय अत्र यहां भित्तिकं घेरा दीवार खनित्रं कुदाल खन्ति श्रमिका मजदूरणी चालयति चलाती है एते ये दोनों बस यानी दो बसें कुत्र कहां गच्छतः जा रहे हैं जा रही हैं रेल स्थानकम स्टेशन अंगुलिय के दो अंगूठियां स्तः हैं सुवर्णकारः सुनार सुनार एतानि ये नपुंसक लिंग बहुवचन कदली फलानि केले के फल मधुराणि मीठे अच्छे पोषकाणि पोषक करवस्त्राणि रुमाल पुराणानि पुराने नूतनानि नए अभ्यासः उच्चारणं कुरुतो फलं गृहं पात्रं पुष्पं द्वारं विमानं कमलं पुस्तकं सूत्रं छत्रं भवनं जलं चित्राणि दृष्ट्वा पदानि उच्चारयत पर्णं क्रीडनकं नारिकेलं संगणकं वातायनं सोपानं उद्यानं उपनेत्रं कंकतं